सुदर्शनाष्टकम्। प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिलदुष्कर्मकर्शन निगमसद्धर्मदर्शन जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। शुभजगद्रूपमण्डन सुरजनत्रासखण्डन शतमखब्रह्मवन्दित शतपथब्रह्मनन्दित प्रथितविद्वत्सपक्षित भजदहिर्बुद्ध्यलक्षित जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। निजपदप्रीतसद्गण निरुपधिस्फीतषड्गुण निगमनिर्व्यूढवैभव निजपरव्यूहवैभव हरिहयद्वेषितारण हरपुरप्लोषकारण जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। स्फुटतटिज्जालपिञ्जर पृथुतरज्वालपञ्जर परिगतप्रत्नविग्रह परिमितप्रज्ञदुर्ग्रह प्रहरणग्राममण्डित परिजनग्राणपण्डित जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। भुवननेतस्त्रयीमय सवनतेजस्त्रयीमय निरवधिस्वादुचिन्मय निखिलशक्ते जगन्मय अमितविश्वक्रियामय शमितविश्वद्भयामय जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। महितसम्पत्सदक्षर विहितसम्पत्षडक्षर षडरचक्रप्रतिष्ठित सकलतत्त्वप्रतिष्ठित विविधसङ्कल्पकल्पक विबुधसङ्कल्पकल्पक जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। प्रतिमुखालीढबन्धुर पृथुमहाहेतिदन्तुर विकटमालापरिष्कृत विविधमाया बहिष्कृत स्थिरमहायन्त्रयन्त्रित दृढदयातन्त्रयन्त्रित जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। धनुजविस्तारकर्तन धनुजविद्याविकर्तन जनितमिश्राविकर्तन भजद विद्यानिकर्तन अमरदृष्टस्वविक्रम समरजुष्टभ्रमिक्रम जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन। द्विचतुष्कमिदं प्रभूतसारम् पठतां वेङ्कटनायकप्रणीतम् विषमेऽपि मनोरथः प्रधावन् न विहन्येत रथाङ्गदुर्यगुप्तः। इति श्रीवेदान्ताचार्यस्य कृतिषु सुदर्शनाष्टकम्।